स्फुरत्सहस्रारशिखाति तीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये। विष्णोर्मुखोत्थानिलपूरितस्य यस्य ध्वनिर्दानवदर्पहन्ता तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये। हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराग्रमृष्टां गदां सदाहं शरणं प्रपद्ये। यज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शार्खं सदाहं शरणं प्रपद्ये। रक्षोऽसुराणां कठिनोग्रकण्ठच्चेददक्षरक्षोणितदिग्धसारं तं नन्दकं नाम हरेः प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये। इमं हरेः पञ्चमहायुधानां स्तवं पठेदनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति। वने रणे शत्रुजलाग्निमध्ये यदृच्छयापत्सु महाभयेषु पठेद्विदं स्तोत्रमनाकुलात्मा सुखी भवेतत्कृत सर्वरक्षः। इति पञ्चायुधस्तोत्रं समर्पयामि।